ॐ श्री गणेशाय नमः। अथ श्री सूर्याष्टकम्। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम्। तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं। सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपम् सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपम् सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेद वेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपम् सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेद वेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपम् सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदाहिकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रम् सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपम् सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदाहिकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रम् सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपम् सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा ह्येकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपम् सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकम् सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यं रूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवम् तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा।